LPC यूनिट 2.3 दया धर्मस्य मूलम्। एकदा कश्चन साधुः प्रसिद्धः प्रयागतीर्थः कुम्भमेलायाः अवसरे अगतवान्। रात्रौ शयानः सः निद्रया स्वप्ने सम्भाषणमग्नो देवो दृष्टवान्। एकः देवः अधरं देवं पृष्टवान्, एतस्मिन् वर्षे कति जनाः तीर्थप्रति आगताः इति। द्वितीयदेवः उक्तवान्, प्रायः 6,00,000 जनाः आगताः स्युः इति। प्रथमदेवः पृष्टवान्, किं भगवान् सर्वेषां सेवां स्वीकृतवान्? एतत्तु तीर्थम् अस्ति, अत्र सर्वे पायात् मुक्तिं प्राप्नुवन्ति एव। तादृशां तु अल्यः एव स्युः, येषां सेवा भगवान् न स्वीकृतवान् स्यात्। एतत् कथम्? यतो हि जनाः यदा तीर्थयात्रा प्रति आगच्छति तदा अपि बहून् कलुषितभावान् स्वीकृत्यम् आगच्छति। अत्र आगत्य अपि न जाने ते किं पायं कुर्वन्ति इति। तर्हि किं तादृशः अपि कोऽपि जनः अस्ति यः कदापि तीर्थप्रति अनागत्य अपि तीर्थयात्रायाः पुण्यफलं प्राप्तवान् स्यात्? सन्ति तु बहवः, परम् अहम् एकस्य एव नाम वदामि। कः अस्ति सः? इति प्रथमदेवः कुतूहलेन पृष्टवान्। बहु दूरे केरले एकस्मिन् ग्रामे कश्चन रामनायकः चर्मकारः वसति। सः कदापि तीर्थं न गतवान्, तथापि तीर्थस्य फलं तु प्राप्तवान्। तावतः एव साधोः निद्रा अपगता। स्वप्नस्य स्मरणं कुर्वन् सः महत् आश्चर्यस्य प्राप्तवान्। तस्मिन् विषये विचारं कृत्वा सः निर्णयं कृतवान् यत् केरल गत्वा चर्मकारस्य रामस्य अन्वेषणं करणीयम् इति। दण्डं कमण्डलुं च स्वीकृत्य सः प्रस्थितवान्। दीर्घाः यात्राः विधाय यथात् कश्चित् सः केरलं प्राप्तवान्। केरले ग्रामे ग्रामे तेन भ्रमणं कृतम्। अन्ते एकस्मिन् ग्रामे तेन चर्मकारः रामः प्राप्तः। तस्य समीपं गत्वा साधुः पृष्टवान्, भ्रातः, कि कार्यं करोति भवान्? राम उक्तवान्, साधु महाराज, पादरक्षायाः निर्माणं कृत्वा जीवामि। कदापि तीर्थयात्रा किं कृतवान्? इति साधुः पृष्टवान्। रामः उक्तवान्, साधु महाराज, अतं तु निर्धनं, तावत् धनं कृतः आगच्छेत् मम समीपे, येन तीर्थप्रति गच्छेयं। मनसि इच्छया सत्याम् अपि तत् कर्तुम् अहम् अशक्तः अस्मि।